नमो नमः। आचार्य द्वितीय वर्षस्य व्याकरणस्य ये छात्राः सन्ति तेषां कृते वाक्यपदीय ग्रन्थस्य ब्रह्मकाण्डस्य अष्टपदार्थीभूतं व्याकरणम् इति विषयम् आदाय एकवारं पुनः भवतां समेषां समक्षम् अहं समुपस्थितः। इतः पूर्वं गतकक्षायां शब्दार्थ सम्बन्धाः नित्याः सन्ति इति विषयः भवद्भिः सर्वैः अधीतः। उक्तं हि भर्तृहरिणा नित्या शब्दार्थ संबंधा समाम्नाता महर्षिभिः सूत्राणां सानुतंत्राणां भाष्याणां च प्रणेतृभिः। सूत्राणां प्रणेतृभिः महर्षिभिः अर्थात पाणिनिना अथ च अनुतंत्राणां प्रणेतृभिः महर्षिभिः अर्थात वार्तिककारैः कात्यायन महोदयैः तथा च भाष्याणां प्रणेतृभिः महर्षिभिः अर्थात महाभाष्यस्य प्रणेतारः ये वर्तन्ते आचार्याः पतञ्जलयः तैः सर्वैः अपि सूत्रकारेण पाणिनिना वार्तिककारेण कात्यायनेन अथ च महाभाष्यकारेण पतञ्जलिना शब्दार्थ संबंधा नित्याः वर्तन्ते इति तैः कथिताः समाम्नाताः। पाणिनिना प्रसोदरादीनि यथोपदिष्टं तदशिष्यं संज्ञा प्रमाणत्वात् इति सूत्रयिता भगवता पाणिनिना शब्दार्थ संबंधस्य नित्यत्वं प्रतिपादितं। सिद्धे शब्दार्थ संबंधे इति उक्तवता वार्तिककारेण शब्दार्थ संबंधस्य नित्यत्वं व्यवस्थापितम्। अथ च सिद्धः शब्दः अर्थः संबंधश्च इति प्रतिपादयता महाभाष्यकारेण शब्दार्थ संबंधस्य नित्यत्वं व्यवस्थापितम्। एतदेव उक्तं भर्तृहरिणा यत् नित्या शब्दार्थ संबंधा समाम्नाता महर्षिभिः। कई महर्षिभिः तसूत्राणां सानुतंत्राणां भाष्याणां च प्रणेतृभिः महर्षिभिः शब्दार्थ संबंधा नित्याः समाम्नाताः कथिताः सन्ति। एतत् गतकक्षायां भवन्तः अधीतवन्तः। इदानीम् अष्टपदार्थीभूतं व्याकरणं वर्तते इति प्रतिपाद्यते। के अष्टपदार्थाः सन्ति? ये अष्टपदार्थाः व्याकरणेन प्रतिपाद्यन्ते तर्हि द्विविधात्मकः शब्दो भवति। द्विविधात्मकः शब्दः अन्वाख्येयः अथ च प्रतिपादकः। अन्वाख्येयः अर्थात प्रकृति प्रत्यय रूपात्मकः शब्दः अन्वाख्येय शब्दः उच्यते। प्रतिपादकः शब्दः पदात्मकः वाक्यात्मकः यः शब्दः स प्रतिपादकः शब्दः इति द्विविधात्मकः शब्दः व्याकरणेन प्रतिपाद्यते। द्विविधात्मकः शब्दः प्रतिपाद्यते तथा च द्वौ अर्थौ प्रतिपाद्यते व्याकरणेन। कौ च तौ द्वौ अर्थौ त अपोद्धार पदार्थाः अर्थात कल्पित प्रत्ययार्थाः कल्पित पदार्थाः काल्पनिकाः अर्थाः प्रकृत्यर्थाः प्रत्ययार्थाः इति अपोद्धार पदार्थाः इति एकः पदार्थः।
अथ च स्थितिलक्षणः लक्षणः अर्थः। द्वितीयश्च अर्थः स्थितिलक्षणः अर्थः, अर्थात् पदार्थः वाक्यार्थश्च स्थितिलक्षणः अर्थः उच्यते। अपोद्धार पदार्थः प्रकृत्यर्थः प्रत्यार्थः उच्यते। तर्हि इमौ द्वौ अर्थौ प्रतिपाद्यते व्याकरणेन। अथ च द्वावपि सम्बन्धौ वर्तेते, द्वौ सम्बन्धौ व्याकरणेन प्रतिपाद्यते। कौ च तौ द्वौ सम्बन्धौ तदानीमुच्यते एकः कार्यकारणभावरूपः सम्बन्धः, वाच्यवाचकभावरूपः सम्बन्धः। वाच्यवाचकभावरूपः कार्यकारणभावरूपः यः सम्बन्धः ज एकः सम्बन्धः सः नव्यवैयाकरणानां मते स च सम्बन्धो भवति। तथा च अपरश्च योग्यभावेन च स्थितः योग्यतारूपः सम्बन्धः इति द्वितीयः सम्बन्धः ये प्राचीनाः वैयाकरणाः सन्ति तेषां मते योग्यतारूपः सम्बन्धः। अनादिबोधकारणत्वयोग्यतारूपः सम्बन्धः प्राचीनवैयाकरणानां नैव भवति इति इमौ द्वौ सम्बन्धौ प्रतिपाद्यते व्याकरणेन। तर्हि द्वौ शब्दौ द्वौ च अर्थौ और द्वौ च सम्बन्धौ अथ च द्वे प्रयोजने प्रतिपाद्यते। के च ते द्वे प्रयोजने? तर्हि एकं प्रयोजनं धर्मोत्पत्तिरूपं प्रयोजनम्, एकं प्रयोजनम् अर्थात धर्मोत्पत्ति जायते। साधु शब्दैः यदि अर्थो विधीयते, साधु शब्देन यदि अर्थः प्रतिपाद्यते तदानीं धर्मोत्पत्तिर्भवति। पूर्णजनकतावच्छेदक धर्म विशेष रूपम साधुत्वम, साधुत्व भावमापन्नः साधु शब्दो भवति। साधु शब्देनैव अर्थो विधेयः नाप शब्देन इति नियमः क्रियते व्याकरणेन। तर्हि धर्मोत्पत्तिरूपम् एकं प्रयोजनं व्याकरणस्य वर्तते। महाभाष्यकारेण तेव उक्तं कि शास्त्रपूर्वके प्रयोगे अभ्युदयस्तत्तुल्यं वेद शब्देन। शास्त्रपूर्वकः यदि प्रयोगः क्रियते तर्हि अभ्युदयः भवति, धर्मो भवति, धर्मोत्पत्तिर्भवति। तद्धर्मोत्पत्तिरूपम् एकं प्रयोजनम्। अथ च द्वितीयं प्रयोजनमस्ति ज्ञानं, ज्ञानरूपम् अपरञ्च प्रयोजनं। द्वितीयं प्रयोजनं ज्ञानरूपं प्रयोजनं। तद्धर्मोत्पत्तिरूपम् एकं प्रयोजनं, ज्ञानरूपम् अपरं प्रयोजनम् इति प्रयोजनद्वयमपि व्याकरणेन प्रतिपाद्यते। इति एते एव अष्टौ पदार्थाः व्याकरणेन प्रतिपाद्यन्ते। अतएव अष्टपदार्थीभूतं व्याकरणम् उच्यते। तर्हि एते अष्टपदार्थाः व्याकरणेन प्रतिपाद्यन्ते। तर्हि पुनः एकवारं भवन्तः शृण्वन्तु के अष्टपदार्थाः वर्तन्ते। ये अष्टपदार्थाः व्याकरणेन प्रतिपाद्यन्ते अर्थात व्याकरणस्य साक्षात् विषयाः वर्तन्ते, ते अष्टपदार्थाः अष्टौ विषयाः के सन्ति। तदानीम् उच्यते कि द्वौ शब्दौ, द्वौ अर्थौ, द्वौ च सम्बन्धौ और द्वे च प्रयोजने इति आहत्य अष्टौ पदार्थाः विवेचिताः वर्तन्ते व्याकरणे, अथवा व्याकरणेन एते अष्टौ पदार्थाः विविच्यन्ते, प्रतिपाद्यन्ते। तदेव उच्यते। इदानीं क्रमेण श्लोकमादाय व्याख्यानं क्रियते। अन्ते अन्तिमः यः श्लोकः वर्तते तत्र साधु असाधुषु, साधुषु असाधुषु जे साधवः शब्दाः सन्ति, जे असाधवः शब्दाः सन्ति, तर्हि साधुषु असाधुषु शब्देषु अस्मिन् शास्त्रे अष्टौ पदार्थाः विवेचिताः वर्तन्ते, उपवर्णिताः सन्ति। तर्हि के च ते अष्टौ पदार्थाः? तदानीम् उच्यते कि अपोद्धार पदार्था ये चार्था स्थितिलक्षणा इमौ द्वौ अर्थौ वर्तेते।
अपोद्धार पदार्था इति एकः अर्थः और स्थिति लक्षणा अर्थः इति द्वितीयः अर्थः इति अर्थद्वयम्। तो अपोद्धार पदार्था इत्यस्य कः अर्थः? प्रकृत्यर्थाः प्रत्ययार्थाः। प्रकृत्यर्थाः प्रत्ययार्थाः अपोद्धार पदार्थाः उच्यन्ते। अर्थात प्रकृत्यर्थः प्रत्ययार्थः अपोद्धार पदार्थः। अपोद्धार पदार्थ शब्दस्य अर्थः कः? काल्पनिकः अर्थः। काल्पनिकः अर्थः अपोद्धार पदार्थः काल्पनिकः अर्थः। काल्पनिकः अर्थाः के सन्ति? प्रकृत्यर्थाः प्रत्ययार्थाः। तदेव उक्तं भर्तृहरिणा उपाया शिक्षमाणानां बालानाम् उपलालना असत्वे वर्तमनि स्थित्वा ततः सत्यं समीयते। एते उपायाः उपलालन मात्रभूताः वर्तन्ते। तर्हि अपोद्धार पदार्थाः काल्पनिका अर्थाः। कथं काल्पनिका अर्थाः? तो अपोध्रियन्ते वाक्यार्थात् पदार्थात् वा विविच्य पृथक् क्रियन्ते इति अपोद्धाराः। अपोद्धाराः विभक्ताः काल्पनिकाः इति अपोद्धारा इत्यस्य अर्थः। पदस्य अर्थाः पदार्थाः अपोद्धाराश्च ते पदार्थाः अपोद्धार पदार्थाः काल्पनिकाः अर्थाः प्रकृत्यर्थाः प्रत्ययार्थाः अपोद्धार पदार्थाः सन्ति। तो प्रकृत्यर्थाः प्रत्ययार्थाः अपोद्धार पदार्थाः वर्तन्ते। और स्थिति लक्षणा अर्थः स्थितम् अप्रच्युतम् एक रूपे अवस्थितं लक्षणं निमित्तं येषां ते स्थिति लक्षणाः एक रूपे अवस्थित लक्षणं बोधकं येषां अर्थानां ते स्थिति लक्षणाः अर्थाः पदार्थाः वाक्यार्थाः वा वर्तन्ते। तर्हि पदार्थाः वाक्यार्थाः स्थिति लक्षणाः अर्थाः उच्यन्ते। तो अपोद्धार पदार्थाः प्रकृत्यर्थाः प्रत्ययार्थाः स्थिति लक्षणाः अर्थाः पदार्थाः वाक्यार्थाः उच्यन्ते। तर्हि इमौ द्वौ अर्थौ वर्तेते। इमौ द्वौ अर्थौ व्याकरणेन प्रतिपाद्यते। इमौ द्वौ अर्थौ साधुषु असाधुषु शब्देषु अस्मिन् शास्त्रे व्याकरणशास्त्रे इमौ द्वौ अर्थौ उपवर्णितौ स्तः। तर्हि अपोद्धार पदार्थाः ये चार्थाः स्थितिलक्षणाः। इदानीं द्विविधात्मकः शब्दः प्रतिपाद्यते। अन्वाख्येयाश्च ये शब्दाः अन्वाख्यायन्ते इति अन्वाख्येयाः। आन उपसर्गपूर्वक ख्या धातोः अचो यत् इत्यनेन यत् प्रत्यये इत्यत् इत्यनेन इकारादेशे गुणे च कृते अन्वाख्येय शब्दः निष्पद्यते। अन्वाख्येय शब्दः निष्पद्यते। अन्वाख्यातुं योग्याः अन्वाख्येयाः। अन्वाख्यातुं योग्याः शब्दाः के सन्ति? अन्वाख्यातुं योग्याः पदे वाक्ये वा वाक्ये पदे वा अन्वाख्यायन्ते ये शब्दाः ते अन्वाख्येया शब्दाः। तो पदे तथा राम इति पदे राम प्रकृतिः वर्तते सुप्रत्ययः वर्तते। गच्छति इति पदे गम प्रकृतिः अस्ति ति प्रत्ययः अस्ति। तर्हि गच्छति इति पदे प्रकृति प्रत्ययः अन्वाख्येयः वर्तते। तर्हि पदे या पदेन प्रकृतिः प्रत्ययश्च प्रतिपादितो वर्तते। प्रकृतिः प्रतिपादिता अस्ति प्रत्ययः प्रतिपादितो वर्तते। तर्हि प्रकृतिः प्रकृत्यात्मकः शब्दः
प्रत्यात्मकः ज शब्दः सः प्रकृत्यात्मकः प्रत्यात्मकः शब्दः अन्वाख्येयः शब्दः उच्यते। तर्हि अन्वाख्येयाश्च ये शब्दाः प्रकृत्यात्मकाः प्रत्यात्मकाश्च शब्दाः अन्वाख्येयाः शब्दाः उच्यन्ते। अन्वाख्येयाश्च ये शब्दाः और ये चापि प्रतिपादकाः प्रतिपादयन्ति इति प्रतिपादकाः प्रति उपसर्गपूर्वक पद धातोः ड़बुल त्रिचौ इत्यनेन लबुल प्रत्यय कृते सति कर्तरि कृत इति सूत्र सहाय्येन कर्तरि अर्थे ड़बुल प्रत्ययः तर्हि अवृद्धौ च सत्यां प्रतिपादकाः प्रतिपादयन्ति इति प्रतिपादकाः प्रकृतीन प्रत्ययांश्च प्रतिपादयन्ति ये ते प्रतिपादकाः प्रकृतीन प्रत्ययांश्च पदानि प्रतिपादयन्ति वाक्यानि वा प्रतिपादयन्ति वाक्येन पदेन वा प्रकृतिः प्रत्ययश्च प्रतिपाद्यते। अतः पदरूपः शब्दः वाक्यरूपो वा शब्दः प्रतिपादक शब्दः उच्यते। रामो गच्छति इत्यत्र रामः गच्छति राम सु गम ति इति एते अर्थाः एते शब्दाः रामः गच्छति इत्यत्र इति वाक्ये प्रकल्पिताः सन्ति। अतः प्रतिपादयन्ति ये ते प्रतिपादकाः वाक्यस्फोटः मुख्य वर्तते। अस्मात् कारणात् वाक्ये एव कल्पनया प्रकृतयः प्रत्ययाश्च प्रतिपादिताः सन्ति। अतः वाक्यं प्रतिपादकम् अस्ति। वाक्यरूपः शब्दः प्रतिपादकः अस्ति पदरूपो वा शब्दः प्रतिपादको वर्तते। तो प्रतिपादयन्ति इति प्रतिपादकाः प्रतिपादकाः अन्वाख्येयाः शब्दाः प्रकृत्यात्मकाः प्रत्यात्मकाः शब्दाः अन्वाख्येयाः शब्दाः उच्यन्ते। प्रतिपादकाः शब्दाः पदरूपाः शब्दाः वाक्यरूपाः वा शब्दाः प्रतिपादकाः शब्दाः सन्ति। तर्हि अन्वाख्येयाश्च ये शब्दाः ये चापि प्रतिपादकाः इमौ द्वौ अन्वाख्येयः शब्दः प्रतिपादक शब्दश्च इमौ द्वौ शब्दौ अस्मिन् व्याकरणशास्त्रे उपवर्णिताः सन्ति प्रतिपादिताः सन्ति। इमौ द्वौ शब्दौ विषयत्वेन अस्मिन् शास्त्रे उपवर्णिताः वर्तन्ते। तर्हि द्वौ अर्थौ द्वौ च शब्दौ कौ द्वौ अर्थौ अपोद्धार पदार्थः स्थितिलक्षणः अर्थः इति द्वौ अर्थौ। अन्वाख्येयाश्च ये शब्दाः द्वौ च शब्दौ अन्वाख्येयाः शब्दाः प्रतिपादकाः शब्दाः इति इमौ द्वौ शब्दौ द्वौ च सम्बन्धौ। इदानीं तो कौ च द्वौ सम्बन्धौ तर्हि कार्यकारणभावेन योग्यभावेन च स्थिता। कार्यकारणभावेन अर्थात् वाच्यवाचकभावेन च स्थिता सम्बन्धा। कार्यकारणभावेन स्थिता सम्बन्धा अस्मिन् शास्त्रे वर्णिता सन्ति। कार्यकारणभावेन वाच्यवाचक भावरूपः च सम्बन्धः स सम्बन्धः द्रव्यवैयाकरणानां मते स सम्बन्धो भवति। कार्यकारणभावः वाच्यवाचक भाव वा सम्बन्धः नव्यवैयाकरणानां मते भवति। तथा च द्वितीयः सम्बन्धः कः योग्यभावेन च स्थिता योग्यतारूपः सम्बन्धः उक्तं हि वैयाकरणभूषणसारे इन्द्रियाणां स्वविषयेषु अनादिर्योग्यता यथा अनादिरवृत्तर्थैः शब्दानां सम्बन्धो योग्यता तथा इंद्रियाणां चक्षुरादीनां स्वविषयेन सह रूपादिना सह जेन प्रकारेण अनादि संबंधः वर्तते। अर्थात चक्षुद्वारा रूपस्य ग्रहणं भवति, चक्षुद्वारा शब्दस्य ग्रहणं न भवति।
श्रोत्रेन्द्रियेण शब्दस्य ग्रहणं भवति, रूपस्य ग्रहणं न भवति। यतो हि श्रोत्रेन्द्रिये शब्द ग्रहण योग्यता वर्तते। शब्द ग्रहण योग्यता श्रोत्रेन्द्रिये, रूप ग्रहण योग्यता चक्षुरिन्द्रिये। चक्षुरिन्द्रिये शब्द ग्रहण योग्यता नास्ति, श्रोत्रेन्द्रिये रूप ग्रहण योग्यता नास्ति। तथा चेन प्रकारेण इंद्रियाणां चक्षुरादीनां स्वविषयेन रूपादिना सह अनादि योग्यता वर्तते, तेनैव प्रकारेण अर्थैः सह शब्दस्य अनादि योग्यता वर्तते। अर्थात घट शब्देन घट रूप अर्थ एव बोध्यते। घट रूपार्थ बोधिका, घट रूपार्थ बोधकत्व योग्यता घट शब्दे एव वर्तते। पट रूपार्थ बोधकत्व योग्यता पट रूपे शब्दे, मठ रूपार्थ बोधकत्व योग्यता मठ रूपे शब्दे। पट रूपार्थ बोधकत्व योग्यता घट शब्दे नास्ति। घट रूपार्थ बोधकत्व योग्यता मठ शब्दे नास्ति। इत्यनेन प्रकारेण अर्थैः सह अर्थेन साकं शब्दस्य अनादिबोधकारणत्व योग्यता रूप संबंधः वर्तते। तदेव अयं सम्बन्धः प्राचीनाः ये सन्ति ते प्रतिपादयन्ति। प्राचीनानां वैयाकरणानां मते योग्यभावेन स्थिता सम्बन्धाः अस्मिन् शास्त्रे उपवर्णिताः सन्ति। तर्हि कार्यकारणभावेन योग्यभावेन च स्थिता। इदानीं प्रयोजनद्वयं प्रतिपाद्यते। तर्हि द्वौ अर्थौ, द्वौ च शब्दौ औ द्वौ च सम्बन्धौ औ द्वे च प्रयोजने। इदानीं द्वे प्रयोजने के च ते द्वे प्रयोजने तद्धर्मे च प्रत्यये चाङ्गं सम्बन्धा सात्वसादिषु। सम्बन्धा इत्यस्य पूर्वार्धेन सम्बन्धः वर्तते। सम्बन्धा कार्यकारणभावेन योग्यभावेन च स्थिता सम्बन्धा अस्मिन् शास्त्रे साधुषु असाधुषु उपवर्णिताः सन्ति। अनेन प्रकारेण अन्वयः कर्तव्यः। इदानीं धर्मे च धर्मोत्पत्तौ धर्मोत्पत्तिरूपम् एकं प्रयोजनं। शब्दस्य ज्ञाने धर्मः आहुस्त्वित प्रयोगे इति जिज्ञासा निराकरणाय भगवता पतञ्जलिना महाभाष्यस्य पस्पशाण्डिके सिद्धान्तितः यत् शास्त्रपूर्वके प्रयोगे अभ्युदयस्तत्तुल्यं वेदशब्देन। शास्त्रपूर्वकः यदि प्रयोगः क्रियते तर्हि अभ्युदयो भवति। तो शास्त्रपूर्वकः प्रयोगः कर्तव्यः, तेन धर्मोत्पत्तिर्जायते। तो व्याकरणेन धर्मोत्पत्तिरूपं प्रयोजनमपि जायते। व्याकरणस्य धर्मोत्पत्तिरूपं प्रयोजनमपि विषयः वर्तते। व्याकरणे विषयत्वेन धर्मोत्पत्तिरूपं प्रयोजनमपि वर्तते। अस्मिन् शास्त्रे वर्णिताः सन्ति। द्वितीयं प्रयोजनं प्रत्यये। प्रत्यय अर्थात ज्ञाने। तो ज्ञान रूपम प्रयोजनम। तो धर्मोत्पत्ति रूपम एकम प्रयोजनम और ज्ञान रूपम द्वितीयं प्रयोजनम। तो साधुषु असाधुषु साध्वसाधुषु धर्मे च प्रत्यये चांगम। ते सब और ते वने एते शब्दाः एते अष्टौ पदार्थाः लिंगैश्च स्वशब्दैश्च। लिंगैश्च माने अर्थात चिन्है यथा अनुबंधा ये सन्ति ते चिन्ह रूपा सन्ति। लिंगपदेन ते अनुबंधाः यथा सिंह धातो ङकार रूपं लिंगमस्ति, एत धातो अनुदात्त रूपं लिंगमस्ति। अनेन प्रकारेण ते लिंगैश्च स्वशब्दैश्च। स्वशब्दैश्च माने स्वशब्दैः और लिंगैश्च अस्मिन् शास्त्रे उपवर्णिताः सन्ति। अस्मिन् शास्त्रे प्रतिपादिताः सन्ति। स्मृत्यर्थम अनुगम्यन्ते। स्मृत्यर्थम अर्थात
लाघवेन शास्त्र प्रवृत्त्यर्थम केचिदेव यथागमम। यथागमम माने आगमम अनतिक्रम्य इति यथागमम। अत्र अव्ययीभाव समासः। अनतिक्रमणे अर्थे अव्ययीभावः। तर्हि यथार्थेषु अनतिक्रमण रूप अर्थोपि आगच्छति। अतः शक्तिम अनतिक्रम्य यथाशक्ति तेनैव प्रकारेण आगमम अनतिक्रम्य यथागमम। आगमानुसारेण आगमम अनतिक्रम्य आगमम अनुरुध्य केचिदेव स्मृत्यर्थम लाघवेन शास्त्र प्रवृत्त्यर्थम केचिदेव माने केचिदेव साधव शब्दा एव अनुगम्यन्ते प्रतिपादिता सन्ति। अस्मिन् शास्त्रे प्रतिपादिता सन्ति। किस प्रतिपादिता सन्ति? केचिदेव अर्थात साधव शब्दा एव। अर्थात यद्यपि साधु शब्दानाम् अपि साधु शब्दानां यदि उपदेशः क्रियते तथापि शब्दोपदेशः भवितुमर्हति। असाधु शब्दानाम् उपदेशो भविष्यति तर्हि अपि साधु शब्दानां ज्ञानं भवितुमर्हति। उभयोपदेशेनापि शब्दानां ज्ञानं भविष्यति। अर्थात महाभाष्यकारेण शब्दानुशासनं कर्तव्यं। तत्शब्दानुशासनं कथं कर्तव्यम् इति जिज्ञासायां तत्र उक्तं कि तत्र जिज्ञासितं यत् किं शब्दोपदेशः कर्तव्यः आवश्यक अपशब्दोपदेशः कर्तव्यः आवश्यक उभयोपदेशः कर्तव्यः। तत्र तेन सिद्धान्तितं यत् शब्दोपदेशः एव कर्तव्यः। तर्हि शब्दोपदेशस्यापि शब्दोपदेशः कथं कर्तव्यः तर्हि अन्यतरोपदेशेन कथं स्यात्। तथा भक्षनियमेन भक्षप्रच्छेदः अभक्षनियमेन भक्षप्रच्छेदः। अभक्षप्रच्छेदेन भक्षनियमः अभक्षप्रच्छेदेन भक्षनियमः गम्यते अभक्षनियमेन अभक्षप्रच्छेदो गम्यते। पंचनखा भक्षा इत्यनेन ज्ञायते कि एततः अन्यः अभक्षः। अभक्षो ग्राम कुक्कुटः अभक्षो ग्राम शुक्रः इत्युक्त्या ज्ञायते यत् एतत् अरण्यो भक्ष इति। तर्हि शब्दोपदेशः कर्तव्यः अन्यतरोपदेशेन कृतं स्यात्। तर्हि अन्यत्र उपदेशः कर्तव्यः अर्थात शब्दस्य उपदेशः कर्तव्यः अथवा शब्दस्य उपदेशः कर्तव्यः। तर्हि उच्यते कि शब्दोपदेशः कर्तव्यः आवश्यक अपशब्दोपदेशः कर्तव्यः। तर्हि महाभाष्यकारेण हेतुद्वयं दत्तं यत् शब्दोपदेशः एव कर्तव्यः नापशब्दोपदेशः। शब्दोपदेशे सति लाघवं भवति। तर्हि लाघवरूपम् एकं प्रयोजनं वर्तते। लाघवरूपः एकः हेतुः वर्तते। तल्लाघवानुरोधात् अर्थात ये अपशब्दाः सन्ति ते बहवः अपशब्दाः सन्ति और शब्दाः अल्पीयांशाः सन्ति। तर्हि शब्दो अल्पीयांशाः वर्तन्ते लाघवरूपं प्रयोजनमस्ति व्याकरणस्य। लघ्वर्थं चाध्येयं व्याकरणम् इति महाभाष्यकारेण प्रतिज्ञातमस्ति। लाघवरूपं प्रयोजनमस्ति व्याकरणस्य। तर्हि लाघवं केषाम् उपदेशे लाघवमस्ति तर्हि साधुशब्दानाम् उपदेशे लाघवमस्ति। कथं लाघवं? यथा गौ इत्येकशब्दस्य गावी गोणी गोता गोपोतलिका इत्येवमादयः बहवो अपभ्रंशाः अनेके अपभ्रंशाः सन्ति। एकैकस्य शब्दस्य अनेके अपभ्रंशाः शब्दाः सन्ति। अतः शब्दोपदेशे लाघवमस्ति। तथा च इष्टान्वाख्यानमपि भवति। द्वितीय हेतु अस्ति एकं लाघवरूपः हेतुः एकः हेतुः और इष्टान्वाख्यानरूपः अपरः हेतुः वर्तते। इष्टान्वाख्यानात् लाघवात् इष्टान्वाख्यानात् शब्दोपदेशः कर्तव्यः। इष्टान्वाख्यानात् अर्थात् महाभाष्यकारेण अथ शब्दानुशासनम् इत्युक्तम् अथ अपशब्दानुशासनम् इति नोक्तम्। शब्दानुशासनम् अस्माकम् इष्टमस्ति। शब्दानाम् अनुशासनं शब्दानां साधुशब्दानां ज्ञानम् अस्माकम् इष्टमस्ति। असाधुशब्दानां ज्ञानम् अस्माकम् इष्टं नास्ति। तर्हि साधुशब्दोपदेशे
इष्ट सिद्धिर्जायते। अतः इष्टनुरोधात् साधव शब्दा एव उपदेष्टव्या इति महाभाष्यकारस्य सिद्धान्तः। तदेव लिखति अत्र भर्तृहरि स्मृत्यर्थं लाघवेन प्रवृत्त्यर्थं इष्टान्वाख्यानानुरोधेन साधव शब्दा एव उपदेष्टव्या इति उक्तम्। स्मृत्यर्थं लाघवेन शास्त्र प्रवृत्त्यर्थं केचिदेव साधव शब्दा एव यथागमम् आगमम् अनतिक्रम्य व्याकरणागमम् अनतिक्रम्य अस्मिन् शास्त्रे एते अष्टौ अर्थाः प्रतिपादिताः सन्ति। अस्तु, अद्य एतावदेव अस्यां कक्षायाम् एतावदेव उक्त्वा विरमामि। पुनः अग्रिमायां कक्षायाम् अग्रिमः श्लोको भविष्यति। अस्तु, सर्वेभ्यो भवद्भ्यः धन्यवादाः। नमो नमः।